శ్రీ గురుచరణారవిందాఖ్యానం నమః. శ్రీరామచంద్ర పరబ్రహ్మణే నమః. చూడామణి పురోగతుకు వలయకుట వసతికి భవోద్భూత భవ్యాయ లీలాకారణం. దాన్ని కించిత్ పరీక్షాదశ సింహావలోకనార్థం కించిత్ ఏదైనా చిత్రం కృతం तत्तु पुनरावृत्ति शीघ्ररूपेण पुनरावृत्त्यर्थं किञ्चित् उपयोगः भवति इति कारणात् यदि मङ्गलवादे पूर्वपक्षः भवति मङ्गलाचरणं लब्धमिति सिद्धान्तपक्षः भवति सिद्धान्तपक्षे तु प्राचीनैयायिकार्थं भवति समाप्तिफलकत्वमेव तत्र मङ्गलवादस्य प्रयोजनमपि नव्यनैयायिका तु विघ्नध्वंसाय एव फलं तद्वारा विघ्नः नास्ति चेत् समाप्तिः जायते। तदेव कार्वत्यहेतुना ईश्वरसिद्धिः पूर्वपक्षः भवति शरीर अजन्यत्वहेतुना सत्प्रतिपक्षः तत्र स्थाप्यते, किन्तु कार्यकारणभाव अनुकूलतर्केण पूर्वपक्षस्य निरसनं क्रियते सिद्धान्तवादिभिः। तदेव पदार्थविभागः द्रव्य गुण कर्म सामान्य विशेष समवाय अभावः सत्पदार्थः तत्र शक्तेः सादृश्यश्च अतिरिक्तपदार्थता आशङ्किता वर्तते वा न वा इति खण्डिता च नैयायिकैः तदपि किञ्चित् अस्माकं शीघ्ररूपेण अवगन्तुं शक्यते एव। पदस्य अर्थः पदार्थः पदार्थत्वं द्रव्यादि सत्ता अन्यतमं व्याप्यते। द्रव्यविभागः पृथिवी जल तेजो वायुवाकाश कालभेदात्मकं मनसि भवति। द्रव्यत्वं पृथिव्यादि नव अन्यतमत्वं व्याप्य भवति। द्रव्यत्वजातमत्वं गुणवत्वं वा द्रव्यसामान्यलक्षणं तत्र तमक्कल चलन्नीनं परापरविभागवति इति पूर्वपक्षः तमसः द्रव्यत्वरूपेण अतिरिक्तद्रव्यत्वरूपेण स्वीकरणीयमिति उच्यते। पूर्वपक्षः तमः द्रव्यं यतः तस्मिन् गुणं रूपवत्वं रूपम् अस्ति नीलरूपम् अस्ति क्रियावत्वं च अस्ति चेत् सिद्धान्तपक्षः किं वदति आलोकभावः एव इदं तमः यद् स्वयं द्रव्यं न भवति नीलक्रियाप्रतीतिः भ्रान्तिः एव नीलत्वं वा क्रियाप्रतीतिः वा तत्र भ्रान्तिरेव इति सिद्धान्तवादिभिः उच्यते। गुणविभागः रूपरसगन्धस्पर्शसंख्या परिमाणप्रदत्तसंयोगविभागपरत्वापरत्वगुरुत्वद्रवत्वस्नेह सुखबुद्धि सुखदुःखेच्छा द्वेषप्रयत्न धर्माधर्मसंस्काराः चतुर्विंशतिगुणाः। द्रव्यत्वभिन्नत्वे सति कर्मत्वभिन्नत्वे सति सामान्यवान् गुणः गुणलक्षणं भवति। उत्पन्नमेनश्च द्रव्ये नास्ति खलु इत्युच्यते चेत् गुणसमानाधिकरण द्रव्यत्वव्याप्तिजातिमत्वं तत्र वक्तव्यमस्ति। समवायेन यदि एकं रसं रूपात् पृथक् इति तत् वर्तते खलु तत्र समवायेन एकस्मिन् अधिकरणे एकरूपयोः सत्त्वात् एकरूपमिति व्यवहारः। किञ्चित् सङ्ग्रहेण परीक्षासमये द्रष्टुमेव एतत् कृतम् एवमस्ति। तदा लघुत्वम् अस्ति लघुत्वम् अस्ति मृदुत्वकठिनत्वादिकम् अस्ति तत्र कथं गुणविभागे एवं चतुर्विंशतिः इति वक्तुं शक्यते इत्युक्ते लघुत्वस्य गुरुत्वाभावरूपत्वात् मृदुत्वकठिनत्वयोः अवयवसंयोगविशेषरूपत्वात् एवं गुणविभागः कृतः। कर्मविभागः उत्क्षेपणापक्षेपणाकुञ्चनप्रसारणगमनानि पञ्चकर्माणि उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणं गमनं तत्रापि भ्रमणादिकं वर्तते खलु भ्रमणं रेषणं शन्दनम् ऊर्ध्वज्वलनम् एव सर्वं वर्तते खलु तेषां का गतिः इत्युक्ते ते सर्वेपि गमने एव तेषाम् अन्तर्भावः इत्युक्तं चेत् सामान्यलक्षणम् इत्यस्य संवेदकत्वं सामान्यलक्षणं भवति। सामान्यत्वं परसामान्यत्व अपरसामान्यत्व अन्यत्र व्याप्यत्वं भवति। न्यायबोधिन्याम् अस्य लक्षणं यसामान्यत्वे सति विशेषान्यत्वे सति समवेतत्वम् इत्युक्ते परसामान्यं भवति किं द्रव्यगुणकर्मसु वर्तमाना सत्ता जातिः भवति। पृथिव्यादपेक्षया द्रव्यत्वगुणत्वकर्मत्व गमनत्वादिकं वर्तते खलु तत्र रूपत्वं गमनत्वम् एतत् सर्वमपि परसामान्यं भवति। तदैव तद् घटत्वाद्यपेक्षया घटपटादिकाद्यपेक्षया पृथिवीत्वं परसामान्यं भवति। पृथिवीत्वादपेक्षया द्रव्यत्वादिकं परसामान्यं भवति। द्रव्यगुणकर्मसु वर्तमान सामान्यजातेः एव सत्ताजातेः तत्र परसामान्यम् इत्युच्यते। सत्ताभिन्नद्रव्यत्वगुणत्वकर्मत्वजातेः अपरसामान्यं भवति। तदेव द्रव्यत्वादपेक्षया पृथ्वीत्वादि भवति अपरसामान्यं पृथ्वीत्वाद्यपेक्षया घटत्वादिकमपि परसामान्यं अपरसामान्यं भवति। परम् इत्युक्ते श्रेष्ठम् अपरम् इत्युक्ते तदन्यत् एवमेव परसामान्यम् अपरसामान्यम् सामान्यलक्षणं तत्र उक्तम्। नमस्कारः, धन्यवादाः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित्
पक्का